यत्पुनः परिनिष्पन्न वस्तुगोचरस्य वाक्यस्य प्रज्ञानमात्रेणापि पुरुषार्थप्रतिवसानात् बालातुरादिपच्छन्दनवाक्यवत् न अर्थसद्भावे प्रामाण्यमिति। अस्य ग्रन्थस्य अर्थः एवं लिखितः वर्तते शुद्धप्रकाशिकायां। वेदान्तवाक्यानि अर्थसद्भावे प्रमाणानि न भवन्ति। अर्थसद्भावे प्रमाणानि न भवन्ति। अर्थसद्भावाभावेपि पुरुषार्थपर्यवसानात् इति। अस्य समुदितस्य वाक्यस्य अर्थसद्भावाभावेपि पुरुषार्थपर्यवसानात् हेतोः वेदान्तवाक्यानि अर्थसद्भावे प्रमाणानि न भवन्ति इत्यर्थः। वाक्यस्य तज्ज्ञानमात्रेणापि पुरुषार्थपर्यवसानात् तज्ज्ञानमात्रेणापि इत्यस्य अर्थसद्भाव अभावेपि इत्यर्थः। अर्थसद्भावविशिष्ट ज्ञानम् अत्र विशिष्टम्। मातृशब्देन विशेषणांशविवच्छेदः। अर्थसद्भावाभावेपि तज्ज्ञानं यद्भवति तदेव ज्ञानं तज्ज्ञानमात्रेणापि इत्यनेन उच्यते। एवञ्च अनेन वाक्येन वेदान्तवाक्यानि अर्थसद्भावे प्रमाणानि न भवन्ति। अर्थसद्भावाभावेपि पुरुषार्थ पर्यवसायित्वात् इति हेतुः लभ्यते। इतोपि स्पष्टतया वक्तव्यं चेत् वेदान्तवाक्यानि न अर्थसद्भावविशिष्ट ज्ञानजनकानि। वेदान्तवाक्यानि अर्थसत्यत्वविशिष्ट अर्थविषयक ज्ञानजनकानि इति प्रतिज्ञा। वेदान्तवाक्यानि न अर्थसत्यत्वविशिष्ट अर्थविषयक ज्ञानजनकानि अथवा वेदान्तवाक्यानि सत्यभूत अर्थ विषयक ज्ञानजनकानि न भवन्ति इति प्रतिज्ञा। सत्यत्वरूप विशेषणाभावेपि पुरुषार्थ हेतुभूत ज्ञानजनकत्वात्। सत्यत्वरूप विशेषणाभावेपि हर्षादिरूपो यः पुरुषार्थः तज्जनक ज्ञानजनकत्वादित्यर्थः। तदानीमेव पक्षसाध्य हेतूनां सम्यक्ता भवति। वेदान्तवाक्यानि सत्यीभूत अर्थविषयक ज्ञानजनकानि स्वजन्यज्ञानस्य प्रयोजनजनकत्वे स्वजन्यज्ञानस्य प्रयोजनजनकत्वे अर्थसत्यत्व अनपेक्षणा। अनपेक्षित अर्थसत्यत्व विशिष्ट पुरुषार्थजनक ज्ञानजनकत्वात्। अनपेक्षित अर्थसत्यत्व विशिष्ट पुरुषार्थ हेतुभूत ज्ञानजनकत्वात् इत्यनुमानं तत्र विवक्षितम्। अनन्तरवाक्यं भाष्ये तदसत् अर्थसद्भावाभावे निश्चिते ज्ञातोऽप्यर्थः पुरुषार्थाय न भवति इति। इदं वाक्यं पक्षविषयकं पक्षदृष्टान्त साधारणं वा इति शुद्धप्रकाशिका। पक्षविषयकम् इत्यस्य पक्षसमर्पकम् इति नार्थः।
पक्षस्य विषये इदं वाक्यं प्रवर्तते इत्यर्थः। कोऽर्थः अर्थसत्यत्वाभाव निश्चये सति ज्ञातोऽप्यर्थः पुरुषार्थाय न भवति। इदं तु तुल्यम् उभयत्र। अर्थसत्यत्वाभाव निश्चयः वेदान्तवाक्यविषये भवति चेत् अन्यत्र बालादि उपच्छन्दनवाक्ये भवति चेत् पुरुषार्थहेतुत्वं परम्परया वाक्यस्य नास्ति। तर्हि अर्थसद्भावाभावनिश्चये सति पुरुषार्थपर्यवसान अभावादित्यर्थः इति लिखितम्। तर्हि अर्थसद्भाव निश्चयाभावः उपाधिः इति लब्धम्। तत्र अनुमाने पश्यन्तु। अनुमाने पक्षः कः? वेदान्तवाक्यानि इति। वेदान्तवाक्यानि सत्यीभूत अर्थविषयक ज्ञान सत्यीभूत अर्थविषयक ज्ञानजनकानि न भवन्ति इत्युक्तम्। सत्यीभूत अर्थविषयक ज्ञानजनकत्वाभावः यत्र अस्ति तत्र अर्थ असद्भाव निश्चयाभावः वर्तते। सत्यीभूत अर्थविषयक ज्ञानजनकत्वाभावः बाल आतुरादुपच्छिन्दन वाक्ये अस्ति। तत्र उपाधिरस्ति। अर्थ असद्भाव निश्चय अभावः वर्तते। अर्थ असद्भाव निश्चयाभावः वर्तते। अर्थ असद्भाव निश्चयः यदा अस्य नास्ति तदानीं सत्यीभूत अर्थविषयक ज्ञान जनकत्वाभावः तत्र भवति। पुरुषार्थः भवतु नावा, पुरुषार्थः भवतु मावा, सत्यीभूत अर्थविषयक ज्ञानजनकत्वाभावः तत्र वर्तते। अर्थ असद्भाव निश्चयाभावश्च वर्तते। अर्थ असद्भाव निश्चयाभावश्च वर्तते। ज्ञातं वा? पक्षे वेदान्तवाक्येषु हेतुः कः? अर्थसत्यत्वनिरपेक्ष प्रयोजन जनक ज्ञानजनकत्वं हेतुः। सामान्यप्रयोजनं नास्ति। अर्थसत्यत्वनिरपेक्ष परम्परया प्रयोजनजनकत्वं नाम अर्थसत्यत्वनिरपेक्ष प्रयोजनहेतुभूत ज्ञानजनकत्वं हेतुः। तत् वेदान्तवाक्येषु अस्ति वा न वा? वेदान्तवाक्येषु अस्ति इति वक्तव्यम्। तत्र अर्थसत्यत्वम् अनपेक्ष्य पुरुषार्थः तु भवति किल? वस्तुतः अर्थसत्यत्वम् अस्ति, तथापि अर्थसत्यत्व अपेक्षा नास्ति। अर्थसत्यत्वनिरपेक्ष निरपेक्षेण प्रयोजनजनकज्ञानजनकत्वम् अत्र अस्ति। वेदान्तवाक्य श्रवणेन आनन्दः भवति। सुगृहे निधिरस्ति इति वाक्यश्रवणेन यथा आनन्दो भवति तत्रापि आनन्दः भवति अस्ति। परन्तु अर्थ असद्भाव निश्चयाभावः नास्ति। अर्थ असद्भाव निश्चयः वर्तते। कदाचित् ब्रह्मास्तित्व तात्पर्याभाव निश्चयः वर्तते किल? ब्रह्मास्तित्व तात्पर्याभाव निश्चयः वर्तते। इत्येव वक्तव्यमिति भाति अत्र। इतोपि स्पष्टता नास्ति। सुतप्रकाशिका अनुसारेण
एवमेव अत्र भवति, एवमेव अत्र वक्तव्यं भवति। तत् परमपि किं आदाचित्कतया यद्भवति तदाश्रित्य अत्र समाधानं क्रियते। भाष्यं तादृशम् अस्ति चेदपि भाष्यस्य तात्पर्यम् अन्यद् भवितुमर्हति किल। एवं मम भाति वेदान्तवाक्येषु कदाचिदपि अर्थ असद्भावनिश्चयः नास्ति। बालोपच्छन्दनादिवाक्येषु कदाचित् अर्थ असद्भावनिश्चयः भवितुम् अर्हति। वेदान्तवाक्येषु तथा नास्ति। भ्रान्तस्य भवति चेत् भ्रान्तस्य भवति इति कथ्यते, कदाचित् शङ्का स्यात्। तर्हि एवं वक्तव्यम्, अर्थ असद्भावप्रमितिः इति वक्तव्यम्। अत्र असद्भावप्रमितिः वर्तते। किं नाम प्रमितित्वम्? दुष्टकरणे अजन्यत्वे सति उत्तरकाल अबाध्यत्वम्। तादृश प्रमितिः वेदान्तवाक्यविषये वर्तते, उपच्छन्दनवाक्ये नास्ति इति रीत्या समाधानं वक्तव्यम् इति मम भाति। एतदुपरि भाष्यकारस्य अत्रैव तात्पर्यं स्यात्। अथ स्यात् न चेतनगतं मुख्यं ईक्षणम् इह उच्यते। चेतनगतं मुख्यं ईक्षणं यद्भवति संकल्परूपं तदत्र न उच्यते, किन्तु प्रकृतिगतं गौणवीक्षणम् उच्यते। इदं कथं भवता ज्ञायते? तत्तेजः ऐक्षत, ता आपः ऐक्षन्त इत्यत्र अचेतनानामेव खलु ईक्षणम् उक्तम्। तत्साहचर्यात् तदैक्षत बहुस्यां प्रजायेय इत्यत्र तच्छब्दवाच्यस्य सतः यद् ईक्षणम् उक्तं तत् प्रधानगत ईक्षणमेव इति पूर्वपक्षः। अचेतनेष्वपि चेतनधर्म उपचारः भवति। उपचारो नाम लक्षणः। वृष्टिप्रतीक्षाः शालयः वर्षेण बीजं प्रतिसञ्जहर्ष इति। वृष्टिप्रतीक्षाः शालयः इत्तावत् लौकिकवाक्यम्, वर्षेण बीजं प्रतिसञ्जहर्ष इति रामायणवाक्यम्। अत्र पश्यतु, वृष्टिप्रतीक्षाः शालयः इत्यत्र प्रतीक्षा चेतनधर्मः शालीनाम् उक्तमस्ति। प्रतीक्षा चेतनधर्मः शालीनाम् उक्तः वर्तते। वर्षेण बीजं प्रतिसञ्जहर्ष इत्यत्र बीजं हर्षाश्रयः उक्तं वर्तते। अतः गौणं वीक्षणम् एव अत्र स्वीकर्तव्यम् इति आशङ्काम् अनुभाष्य परिहरति गौणश्चेत् नात्वशब्दात्। अनुभाषणं गौणश्चेदिति, नात्वशब्दादिति खण्डनम्। गौणेक्षणसाहचर्यादि सतोपि ईक्षणव्यपदेशः, सतोपि ईक्षणव्यपदेशः गौणः इति। प्रकृतेः ईक्षणं किं रूपं? सृष्टि औन्मुख्यरूपम्। तदेव उच्यते सर्गनियतपूर्वावस्थाभिप्रायः। सृष्टि औन्मुख्यं प्रकृतेः वर्तते किल, तदुन्मुखत्वमेव अत्र ईक्षणम् इत्युच्यते। तन्न ऐदुदात्यमिदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इत्यत्र सच्छब्दशब्दस्य आत्मशब्देन व्यपदेशः वर्तते। एतदात्मैव ऐदुदात्यं स्वार्थे षण्यम्। एषः आत्मा यस्य तत् एतदात्मा, एषः आत्मा यस्य तत् एतदात्मा, एतदात्मैव ऐतदात्म्यम् इत्युच्यते। तत्र आत्मशब्दः वर्तते। सच्छब्दवाच्यस्य आत्मशब्देन व्यपदेशः वर्तते।
एतदुक्तं भवति इति प्रश्नः भवति। मृदात्मको घटः इत्यस्ति, तत्र आत्मशब्दः स्वरूपरः वर्तते, तद्वत् अत्रापि भवतु इति चेत् तथा नास्ति। ऐतदात्म्यमिदं सर्वं स आत्मा इत्यत्र चेतनाचेतनप्रपञ्चं सर्वमपि इदमिति निर्दिश्य सतः आत्मत्व उपदेशः क्रियते। चेतनाचेतनप्रपञ्चं सर्वम् उद्दिश्य प्रकृतेः अभेदः वक्तुं न शक्यते। चेतनेषु तदन्तर्गतेषु प्रकृत्यभेदस्य बाधितत्वात्, अतः अत्र आत्मशब्दः स्वरूपरः नास्ति, ज्ञायते वा? अतः तेजोवर्णानामपि परमात्मैव आत्मेति तेजप्रभृतयोऽपि शब्दाः परमात्मनेव वाचकाः। तदेव वदति गौणेक्षणसाहचर्यादिति त्वया उक्तं किल, तत्रापि गौणेक्षणं नास्ति। तत्तेज ऐक्षत सा आपः ऐक्षन्त इत्यत्र तेज आदिशब्दः परमात्मपरः, तेजशरीरक परमात्मपरः, अपशरीरक परमात्मपरः अस्माकं सिद्धान्ते। हन्ताहमिमाः तिस्रो देवताः अनेन जीवेन आत्मनानुप्रवेश्य नामरूपे व्याकरवाणी इति श्रुतिः अत्र स्मार्यते भगवता। तेज आदिशब्दः भगवद्वाचकः कथं भवितुमर्हति इति प्रश्नः। इति उच्यते तेजोतस्तथा ह्यः इति तेजोधिकरणं वर्तते। तस्मिन् अधिकरणे तेज आदेः जलादिः भवति किल, आकाशाद् वायुः, वायोरग्निः, अग्नेरापः, अद्भ्यः पृथिवी। तेज आदेः जलादिः भवति किल, तत्र तेजसः जलस्यैव कारणत्वं वा इति पृष्ट्वा न तच्छरीरकपरमात्मनः एव कारणत्वम् इति सिद्धान्तं विधाय अन्ते चराचरव्यपाश्रयस्तु स्यात् तद्व्यपदेशो भाक्तः तद्भावभावित्वात् इति सूत्रेण सर्वे शब्दाः भगवद्वाचकाः इति निगमितं बादरायणेन। चराचरव्यपाश्रयस्तु स्यात् तद्व्यपदेशो भाक्तः इति सूत्रे इदम् उक्तं, किमुक्तं? नामरूपव्याकरणश्रुत्या भगवान् जीवद्वारा सर्वेषु वस्तुषु अनुप्रविश्य तत्तदाकारवान् भवति, तत्तत् शब्दवाच्यश्च भवति इति। एवञ्च तेज आदिशब्दाः भगवद्वाचकाः इत्यत्र अनुपत्तिर्नास्ति। तत्र भगवद्वाचकत्वे तत्तेज ऐक्षत इत्यत्र ईक्षणव्यपदेशः मुख्य एव। एवञ्च गौणेक्षणसाहचर्यात् तदैक्षत इत्यत्र ईक्षणम् अमुख्यम् इति भवता यदुक्तं तद् अयुक्तम्। तत्रैव गौणेक्षणं नास्ति, तद् मुख्यमेव ईक्षणम् इति। यतश्च न प्रधानं सच्छब्द प्रतिपाद्यम्। तत्र उत्तरसूत्रस्य अवतरणं करोति। कारणत्व औपयिक ईक्षणधर्मण निरूपणेन परमात्मत्वं सच्छब्दवाच्यस्य समर्थितं सूत्रद्वयेन। प्रथमसूत्रेण समर्थितं, द्वितीयसूत्रे आक्षिप्य पुनः समर्थितम्। इतः परं कारणत्व समनयतः कश्चित् धर्मः वर्तते, मोक्षप्रदत्वाख्यो धर्मः। कारणं तु ध्येयः इत्यस्ति। जगत्कारणं वस्तु ध्येयम्,
जगत्कारणमेव वस्तु मोक्षप्रदं भवति इत्युक्तम्। तन्निष्ठस्य मोक्षोपदेशादि सूत्रेण मोक्षप्रदत्वं तावत् सच्छब्दवाच्यस्य उक्तमस्ति। अतोपि सच्छब्दवाच्यमेव जगत्कारणम् इत्युच्यते। मुमुक्षोः श्वेतकेतोः तत्त्वमसि इति सदात्मकत्व अनुसन्धानम् उपदिश्य तन्निष्ठस्य सन्निष्ठस्य सच्छब्दस्य सत् तच्छब्दस्य सद तन्निष्ठस्य तस्य तावदेव चिरं यावत् न विमोक्ष्ये अथ सम्पत्स्ये इति शरीरपातमात्रान्तरायः ब्रह्मसम्पत्तिलक्षणो मोक्षः इति उपदिशति। अस्य वाक्यस्य अर्थः मया पूर्वे उक्तः। तस्य तावदेव चिरम् इत्यत्र मे इति अध्याहर्तव्यम् अथवा अध्याहारः नास्ति चेत् विमोक्ष्ये इत्यत्र विमोक्ष्यते इति अर्थवर्णनं कर्तव्यम् इत्यादिकं मया पूर्वमेव उक्तम्। तत्र शरीरपातमात्र अन्तरायः ब्रह्मसम्पत्तिलक्षणः मोक्षः इति येन अनेन किम् आयाति? अनेन किम् आयाति? सच्छब्दवाच्यं यद्वस्तु तन्निष्ठस्य मोक्षः उक्तः। प्रधाननिष्ठस्य मोक्षः नास्ति। प्रधानमेव यदि कारणं स्यात् तर्हि तदात्मकत्व अनुसन्धानं क्रियते चेत् मोक्षः न भवति। ब्रह्मात्मकत्व अनुसन्धाने मोक्षः भवति, प्रधानात्मकत्व अनुसन्धाने मोक्षः भवति। यथा कृतस्मिन् लोके पुरुषो भवति तथेतत्प्रीत्य भवति। अयम् आशयः यथा क्रतुः अस्मिन् लोके पुरुषो भवति तथा इतः प्रेत्य भवति। क्रतुशब्दस्य उपासनमर्थः। यत्प्रकारक उपासनं करोति पुरुषः तथा इतः प्रेत्य अनुभवति। इतः प्रेत्य तथा भवति इत्यस्ति, अनुभवति इति वक्तव्यम्। पश्यतु, अनुभवति इत्यर्थः भवतु अथवा तथैतः प्रेत्य भवति इत्यस्य यथाश्रुतार्थः वा स्वीक्रियताम्। यथा कृतुः अस्मिन् लोके पुरुषो यत्प्रकारक उपासनवान् भवति तत्प्रकारवान् भवति इत्युक्तौ प्रधानात्मकत्व अनुसन्धानं यदि अयं करोति तदानीम् अस्य किं भवति? प्रधानात्मकत्वमेव भविष्यति। प्रधानात्मकत्व अनुसन्धानं क्रियते चेत् अचेतनसम्पत्तिरेव भवति। अचेतनसम्पत्तिः इति शब्दस्य प्रधानात्मकत्वमेव भवति इत्यर्थः। अत्र आत्मशब्देन किं वक्ष्यते? सिद्धान्ते आत्मशब्देन शरीरप्रतिसम्बन्धिपदार्थः विवक्षितः। अत्र अचेतनसम्पत्तिरेव भवति इत्युक्तं किल? तत्र उक्तं किल? अत्र ऐदात्म्यम् इत्यस्य कोऽर्थः? एतच्छब्दस्य प्रकृतिः अर्थः। ऐदात्म्यमिदं सर्वम् इत्यत्र प्रकृत्यात्मकत्वम् उक्तम्। प्रकृत्यात्मकत्वम् उक्तम् इत्यर्थवर्णनं यदि क्रियते तर्हि भगवता एवं लिखितं वर्तते अचेतनसम्पत्तिरेव भवति इति। तस्य कोऽर्थः इति अचेतनप्राप्तिरेव भवति। अचेतनप्राप्तिरेव भवति। तर्हि ऐदात्म्यम् इत्यस्य कोऽर्थः भवति? पूर्वपक्षरीत्या ऐदात्म्यम् इत्यस्य प्रधान अभिन्नत्वम् इति नार्थः। न हि चेतनस्य पुरुषस्य प्रधान अभिन्नत्व उपासनं भवितुमर्हति। तथा सति इदम् उपासनम् आहार्यं स्यात्। तथा सति इदम् उपासनम् आहार्यं स्यात्। तर्हि प्रधानात्मकत्व अनुसन्धानम् इत्यस्य कोऽर्थः?
पूर्वपक्षे चेत् प्रधानसम्बन्ध उपासनं यदि क्रियते तर्हि प्रधानसम्बन्धः एव भविष्यति इति खण्डने तात्पर्यं भाष्यकृतः। प्रधानसम्बन्धित्वेन उपासनं यदि क्रियते तदा प्रधानसम्बन्धे एव फलं भविष्यति इत्यर्थः। न च महतापितृसहस्रेभ्यः वत्सरतरं शास्त्रम् एवंविध तापत्रय अधिगति हेतुभूताम् अचित् सम्पत्तिम् उपदिशति। अयम् अर्थः उत्तरत्र व्यक्तः। प्रधान संबंधित्वेन आत्मानं यदि अयम् अनुसन्धत्ते तर्हि फलमपि प्रधान सम्बन्धः एव भविष्यति। प्रधान सम्बन्धः यदि भविष्यति तर्हि प्रकृति सम्बन्धः भविष्यति इत्यर्थः। प्रकृति सम्बन्धार्थमेव एतावान् उपदेशो वा? इदानीमयं प्रकृति सम्बन्धी अस्ति, पुनः प्रकृति सम्बन्धार्थम् एतावान् उपदेशः क्रियते वा? मातापितृसहस्रेभ्यो वत्सरतरं शास्त्रम्। मातापितृसहस्रेभ्यः वत्सरतरं शास्त्रम् इति शबरस्वामिनः वाक्यम्। वात्सल्यं नाम दोषेऽपि गुणत्वानुसन्धानम् इति। मन्ये माता जडैव सुते वत्सला मादृशेत्वम् इति दयाशतके वर्तते आचार्योक्तिः। मन्ये माता जडैव सुते, जडे सुते माता यथा वत्सला भवति तथा हे दये मयि तुम वत्सला भव। तथा भवति मन्ये तत्र मयि वत्सला भवसि इत्यर्थः भवतु। अत्र प्रकृतिसम्बन्ध अनुसन्धानेन प्रकृतिसम्बन्धः भवति इति कथनं सर्वथा अयुक्तम्। तापत्रय अभिगति हेतुभूताम् अचित् सम्पत्तिम् उपदिशति। तापत्रय अभिगति हेतुभूताम्। अयं तापत्रय अभिगतः वर्तते। अभिगतेः हेतु दृढीकरणार्थम् एतादृश उपदेशं शास्त्रं करिष्यति वा इति। अत्र यथाकृतरस्मिन् लोके पुरुषो भवति तथेतप्रेत्यो भवति इत्यस्ति किल। यथाकृतुः अस्मिन् लोके पुरुषो भवति यथा तत्र अयम् अनुसन्धत्ते प्रकृतिसम्बन्धित्वेन आत्मानम् अनुसन्धत्ते चेत् अनन्तरं प्रकृतिसम्बन्धम् अनुभवति इत्यर्थवर्णनम् अत्र अर्थवर्णनं तात्पर्यविषयः। इदं सर्वम् इत्यत्र इदं शब्देन चेतनोपि गृहीतः एव। चेतनं गृहीतः, चेतनाचेतनप्रपञ्चः तत्त्वमसि इति तावत् त्वमपि प्रधानसम्बन्धी एव इत्यर्थः। इति पूर्वपक्षे हे यत्वावचनाच्च इतश्चन प्रधानम्। तत्र हेत्वन्तरेण सच्छब्दवाच्यं प्रधानं न इति वदति। तत्त्वमसि इत्यत्र सदात्मकत्व अनुसन्धानं नोपदिश्यते। पूर्वपक्षी पृच्छति त्वम् असि इत्यत्र सदात्मकत्व अनुसन्धानं नोपदिश्यते, किन्तु स्थूलोऽहम् इति यः भ्रमः वर्तते लोके तस्य भ्रमस्य अनुवादः क्रियते। तत् प्रधानं त्वं नाम चेतनः, चेतनस्य प्रधान आत्मकत्वम् अनुसन्धातव्यम् इति रोचते। तादृश अनुसन्धानम् अस्ति इत्युच्यते। वयं सर्वे कथम् अनुसन्धानं कुर्मः? स्थूलोऽहं कृशोऽहम् इति किल अनुसन्धानं कुर्मः। तदेव अत्र उच्यते। मुमुक्षोः श्वेतके तत्र स्थूलोऽहमिति देहात्मभ्रमः यः वर्तते तस्य अनुवादः क्रियते। अतः सच्छब्दवाच्यस्य ज्ञानं मुमुक्षुणा हानार्थम्। मुमुक्षुणा सच्छब्दवाच्यं प्रधानं किमर्थं ज्ञातव्यं? हानार्थं ज्ञातव्यम्। एवमेव साङ्ख्याः वदन्ति।
प्रकृतिविवेकज्ञानम् एव मोक्षार्थं भवति इति वदन्ति। प्रकृतेः ज्ञानं किमर्थम् उच्यते? प्रकृतेः ज्ञानम् अस्ति चेदेव तद्विवेकः भविष्यति इति तत्र उक्तमस्ति। तत्र वदति हेयत्वावचनाच्च तथा सति सच्छब्दवाच्यम् अत्र हेयम् इति उच्येत श्रुतौ तथा नोक्तम्। तदा मुमुक्षोः श्वेतकेतोः तदात्मकत्वं मोक्षविरोधित्वात् हेयत्वेनैव उपदेश्यं स्यात् न च तत्क्रियते। प्रत्युत उपदेयत्वेनैव उपादेयत्वेनैव उपदिश्यते। तत्त्वमसि तस्य तावदेव चिरम् इत्युपदिश्यते। इतश्च न प्रधानम् प्रतिज्ञाविरोधात्। तत्र वदति तत्र उपक्रमे सच्छब्देन प्रकृतिः उक्ता, अनन्तरं प्रकृत्यात्मकत्व उपदेशः कृतः, उत्तरत्र उपादेयत्वेन प्रकृत्यात्मकत्वम् उपदिष्टं कथं भवितुमर्हति इति सिद्धान्तिना पृष्टम्। तत्र पूर्वपक्षी वदति उपक्रमे सच्छब्देन प्रकृतिः उच्यते इति निर्णीतं चेत् तदनुरोधेन उत्तरग्रन्थाः नेतव्याः कथञ्चित् इति चेत् प्रतिज्ञाविरोधात् इति सिद्धान्तसूत्रम्। उपक्रमप्राबल्यात् उत्तरत्र तद्विरोधेन यत्किञ्चित् वर्तते चेत् तत्सर्वम् अन्यथा नेयम् इति पूर्वपक्षः। तत्र सिद्धान्तः उच्यते प्रधानकारणत्वे प्रतिज्ञाविरोधश्च भवति। उपक्रमविरोधः इति भवता उक्तम्। उपक्रमः मम अनुकूलः। वाक्योपक्रमे हि एकविज्ञानेन सर्वविज्ञानं प्रतिज्ञातम्। कस्मिन् भगवः विज्ञाते सर्वमिदं भवति। आत्मनि खलु अरेदृष्टेषु ते मते विज्ञाते स इदं सर्वं विज्ञातमिति समानप्रकरणवाक्ये सर्वशब्दः वर्तते। अत्र तु सर्वशब्दः नास्ति। येनाश्रुतं श्रुतं भवति अमृतं पदम् इत्येव वर्तते। सर्वशब्दः नास्ति चेदपि समानप्रकरणे सर्वशब्दः अत्र प्रयुक्तः इति कृत्वा एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा पूर्वं कृता वर्तते वाक्योपक्रमे। तच्च प्रतिज्ञानं कार्यकारणयोः अनन्यत्वेन कारणभूत सद्विज्ञानात् कार्यभूत चेतनाचेतन प्रपञ्चस्य ज्ञाततया उपवादनीयम् किल? तत्तु प्रधानकारणत्वेन सम्भवति। कार्यवर्गे चेतनोऽपि अन्तर्भूतः। सः चेतनः प्रधानस्य कार्यं नास्ति। प्रधानस्य ज्ञानेन अचेतनपदार्थानां ज्ञानं भवितुमर्हति। चेतनस्य कथं ज्ञानं भवति? प्रधानस्य ज्ञानेन चेतनपदार्थस्य ज्ञानं न भवति। चेतनस्य प्रधानकार्यत्वं नास्ति। कारणविज्ञानेन कार्यस्य विज्ञानं भवति। तदेव वदति चेतनवर्गस्य प्रधानकार्यत्वाभावात् प्रधानविज्ञानेन चेतनवर्गविज्ञानाशुद्धिर्विद्यते। स्वाप्ययात् इत्यत्र इतश्च न प्रधानम् अवतरणं मया पुनः उच्यते। अत्र अवतरणं सुलभं। श्रुतप्रकाशिकायाम् एवम् उक्तम् एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा या सा कार्यकारणभावनिबन्धना तद्वत् सुषुप्तौ परमात्मनि लयः चेतनस्य उक्तः किल? सोऽपि कार्यकारणभावनिबन्धनः इति कृत्वा इदं सूत्रं सङ्गतम् इत्यर्थः। तावादेव अर्थः।
अन्यः अर्थः मया अवतरणरूपेण उक्तः सः त्यक्तव्यः। एवं कार्यकारणभावनिबन्धनत्वं सुषुप्तौ यो लयः परमात्मनि चेतनस्य तत्रापि वर्तते इति कृत्वा इदं सूत्रं प्रवृत्तम्। स्वाप्ययात् इत्यनेन सच्छब्दवाच्यं ब्रह्मैव इति युक्त्यन्तरेण साध्यते। तदेव सच्छब्दवाच्यं प्रकृत्य आह स्वप्नान्तं मे सौम्यमिजानीहि इति। स्वप्नान्तं नाम सुषुप्तिः। स्वप्नान्तं मे उपदिश्यतः मम वचनात् श्वेतकेतो विजानीहि इति पिता वदति। यत्र नाम यदा एतत् पुरुषः स्वपिति नाम सता सौम्य तदा सम्पन्नो भवति तदा सता सच्छब्दवाच्येन सम्पन्नः प्रलीनः भवति। स्वम् अपीतो भवति। स्वम् परमात्मानम् अपीतः लीनः परमात्मानं प्राप्तः इत्यर्थः। स्वस्मिन् लीनः इत्यर्थः। तस्मादेनं स्वपिति इत्याचक्षते। यतः अयं स्वशब्दार्थे परमात्मनि लीनः अतएव इमं पुरुषं जनाः स्वपिति इति आचक्षते। वस्तुतः स्वपिति इत्यस्य इदं निर्वचनं नास्ति। इदं तु वैदिकं निर्वचनं। लोके स्वपिति इत्यस्य स्वम् अपीति इत्यर्थः नास्ति। स्वम् अप्येति लोके स्वपिति इत्यस्य स्वम् अप्येति इति अर्थवर्णनं न कर्तव्यम्। श्रुतिः वदति तस्मादेनं स्वपिति इत्याचक्षते इति। स्वं हि अपीतो भवति हि यतः स्वं स्वशब्दवाच्यं परमात्मानम् अपीतः प्राप्तः तत्र लीनः भवति इति सुषुप्तं जीवं सता सम्पन्नं स्वमपीतः स्वस्मिन् प्रलीनः इति व्यवदिशति। प्रलयश्च स्वकारणे लयः किल कारणे एव लयः भवितुमर्हति अन्यत्र लयः न भवति। न च अचेतनं प्रधानं चेतनस्य जीवस्य कारणं भवितुमर्हति। अचेतनस्य प्रधानस्य जीवं चेतनं प्रति कारणत्वं तु नास्ति। कारणत्वाभावे तत्र लयः न भवितुमर्हति। लयस्तु सच्छब्दवाच्ये उक्तः वर्तते अतः सच्छब्दवाच्यम् अचेतनं न। स्वमपीतो भवति आत्मानमेव जीवः अपीतो भवति इत्यर्थः। तदेव उपादयति। स्वमपीतो भवति इत्यस्य अर्थः आत्मानमेव जीवः अपीतो भवति इत्यर्थः। प्रलयश्च स्वकारणे लयः न च अचेतनं प्रधानं चेतनस्य जीवस्य कारणं भवितुमर्हति। अतः सच्छब्दवाच्ये जीवस्य यो लयः उक्तः स लयः सच्छब्दवाच्यं प्रधानव्यतिरिक्तं सूचयति। सच्छब्दवाच्यः अचेतनः न भवितुमर्हति। अचेतनस्य चेतनकारणत्वाभावात्। अतः सच्छब्दवाच्यं प्रधानभिन्नमेव वक्तव्यम्। स्वमपीतो भवति इत्यस्य अर्थवर्णनं क्रियते। स्वम् आत्मानम् एव जीवः अपीतो भवति इत्यर्थः। चिद्वस्तुशरीरकं तदात्मभूतं ब्रह्मैव जीवशब्देन अभिधीयते इति नामरूपव्याकरणश्रुत्या उक्तम्। आत्मानमेव जीवः अपीतो भवति इति अर्थवर्णनं कृतम्। जीवो नाम कः
चेत् चिद्वस्तुशरीरकं ब्रह्मैव। अत्र जीवशब्देन चिद्वस्तुशरीरकं ब्रह्म उच्यते। स्वम् अपीतो भवति। स्वं ब्रह्म अपीतो भवति। कः अपीतो भवति? जीवः अपीतो भवति। जीवः ब्रह्मणि कथं लयं प्राप्नोति इति पुनः प्रश्नः। तत्र उच्यते जीवः ब्रह्मणि लयं प्राप्नोति इत्यस्य जीवशरीरकं ब्रह्म, जीवशरीरकं ब्रह्म ब्रह्मणि लयं प्राप्नोति इत्यर्थः। कार्यकारणयोः अभेदः अपेक्षितः। जीवशरीरकं ब्रह्म ब्रह्मणि लयं प्राप्नोति। कार्यकारणयोः अभेदे सत्येव स्वकारणे कार्यस्य लयः वक्तुं शक्यते। कार्यकारणयोः भेदे सति लयः वक्तुं न शक्यते। जीवशब्देन ब्रह्म कथं वक्तुं शक्यते चेत् नामरूपव्याकरणश्रुत्या तत् ज्ञायते। तदेव उच्यते जीवशब्दाभिधेयं तद् ब्रह्म प्रलयकाले इव सुषुप्तिकालेऽपि नामरूपपरिष्वङ्गाभावात् केवल सत्शब्दाभिधेयं भवति इति तथा सौम्य तथा सम्पन्नो भवति सोऽपीतो भवति इत्युच्यते। अत्र कः विशेषः? सत्शब्दवाच्ये ब्रह्मणि लयः उच्यते इति कथमस्य अभिप्रायः कः चेत् प्रलयकाले नामरूपविभागं विना सर्वे चेतनाचेतन पदार्थाः सन्ति। तद्वारा नामरूपविभागरहितः भवति परमात्मा। स्वविशेषणेषु नामरूपविभागः नास्ति चेत् विशेष्यभूतः परमात्मा सूक्ष्म चेतनाचेतन शरीरकः भवति। नामरूपविभागाभावविशिष्टः भवति। एतावत् ज्ञातं वा? तथा सति प्रलयकाले सच्छब्दवाच्यः भवति जीवः। नाम नामरूप परिष्वङ्गविशिष्टः जीवः। तद्वारा नामरूप परिष्वक्तः परमात्मा इदानीन्तनः प्रलयकाले नामरूप परिष्वङ्गरहितः आसीत्। एवञ्च प्रलयकाले नामरूप परिष्वङ्गरहितः जीवशरीरकः परमात्मा इति कृत्वा स परमात्मा सच्छब्दवाच्यः। तद्वदेव सुषुप्तिकालेऽपि नामरूपपरिष्वङ्गः परमात्मनः नास्ति। परमात्मनः नास्ति इति कृत्वा परमात्मा सच्छब्दवाच्यो भवति इति प्रतिपादयितुं तथा सौम्य तदा सम्पन्नो भवति। स्वम् अपीतो भवति इत्युक्तम्। तथा सच्छब्दवाच्येन तदा सम्पन्नो भवति जीवः। जीवशब्दाभिधेयः जीवशरीरकः परमात्मा तथा सम्पन्नो भवति। तथा सम्पन्नः सति लीनो भवति। सत् अभवत्। नामरूपविभागरहितः अभवत्। कथं? सुषुप्तिकाले देवः मनुष्यः इत्यादि नामरूपविभागः नास्ति। नामरूपविभागं विना ब्रह्मणि
अयं जीवः एकीभवति सुषुप्तिकाले पृथक्कृत्य ज्ञातुं न शक्यते इत्यर्थः। तत्र प्रश्नः पृथक्कृत्य केन ज्ञातुं न शक्यते इति चेत् स्वेन ज्ञातुं न शक्यते। इदानीम् अहं देवः मनुष्यः अहम् एकः स्वः दीर्घः इत्यादिरीत्या अनेन ज्ञायते। सुषुप्तिकाले यदा अयं लीनः भवति, अयं लीनः नाम एतद् जीवः परमात्मनि यदा लीनः भवति तस्य कोऽर्थः एतज्जीवशरीरकः परमात्मा कारणे लीनः भवति। तदानीं तत्र नामरूपविभागः नास्ति। तदेव अत्र उच्यते स्वम् अपीतो भवति इत्युच्यते। तथा समानप्रकरणे बृहदारण्यके नामरूपपरिष्वङ्गाभावेन प्राज्ञेनैव परिष्वङ्गात् प्राज्ञेन आत्मना सम्परिष्वक्तः न वाक्यं किञ्चन वेदनान्तरम् इत्युक्तम्। बृहदारण्यके समानप्रकरणे नाम सुषुप्तिप्रकरणे प्राज्ञेन परमात्मना सम्परिष्वक्तः न वाक्यं किञ्चन वेद न अन्तरम्। प्राज्ञः प्रज्ञः इति प्राज्ञः प्रकर्षेण यः ज्ञः सः प्रज्ञः इति वक्तव्ये तत्र व्याकरणसूत्रेण प्राज्ञः इति भवति। प्रज्ञ एव प्राज्ञः। प्राज्ञः कः? सर्वज्ञः परमात्मैव तेन सम्परिष्वक्तः न वाक्यं किञ्चन वेदनान्तरम् इति तत्र सुषुप्तिप्रकरणे तथैव उक्तमस्ति। नामरूपपरिष्वङ्गाभावः सुषुप्तिकाले वर्तते इति। तत्र सदा सम्पन्नः भवति सत्त्वेन सम्पन्नः भवति। सदा सच्छब्दवाच्येन परमात्मनः सम्पन्नः भवति, एकी भवति, सति लीनो भवति इत्यर्थः। सति लयः कस्य? जीवस्य। जीवस्य कथं लयः इति चेत् जीवशरीरक परमात्मनः लयः। अस्माकं सिद्धान्ते कारणमपि ब्रह्म कार्यमपि ब्रह्म। कार्यं स्थूलशरीरकं ब्रह्म, स्थूलशरीरकस्य ब्रह्मणः नामरूपविभागविशिष्टस्य ब्रह्मणः परम्परया नामरूपविभागविशिष्टस्य ब्रह्मणः सुषुप्तिकाले सच्छब्दवाच्ये ब्रह्मणि लयः। तथा लयः भवति चेत् सदैव भवति इत्यर्थः। आमोक्षात् जीवस्य नामरूपपरिष्वङ्गादेव हि स्वव्यतिरिक्तविषयज्ञानोदयः। मोक्षपर्यन्तं नामरूपपरिष्वङ्गादेव स्वव्यतिरिक्तविषयज्ञानं भवति। स्वव्यतिरिक्तविषयज्ञानोदयः नामरूपपरिष्वङ्गादेव भवति किल। इदानीं मम नामरूपपरिष्वङ्गः वर्तते। नामपरिष्वङ्गो नाम किञ्चित् शब्दवाच्यत्वं, रूपपरिष्वङ्गो नाम कश्चित् आकारः। एतदुभयम् अस्ति चेदेव स्वव्यतिरिक्तविषयज्ञानं मम भवति मोक्षपर्यन्तं। नामरूपविभागः मम नास्ति इति मन्यता। सदैव तत्र सृष्टेः प्राक्काले तदानीमपि अहम् आसं किल, तदानीं मम ज्ञानमासीत् वा? भगवता अविभक्ततया अहम् आसम्, भगवता अविभक्ततया अहम् आसम्, तदानीं मम न, तदानीं तावत् स्वव्यतिरिक्तविषये ज्ञानम् आसीत् वा? यदा तावत् नामरूपपरिष्वङ्गो भवति तदानीं मम किञ्चित् ज्ञानं भवति। धर्मभूतज्ञानस्य ईषत्परः भवति। सुषुप्तिकाले हि नामरूपे विहाय सता सम्परिष्वक्तः पुनरपि जागरदशायां नामरूपे परिष्वज्य तत्तन्नामरूपो भवति इति सुप्त्यन्तरे स्पष्टमभिधीयते। सुषुप्तिकाले नामरूपविभागः नास्ति त्यजति। पुनः जागरदशायां नामरूपपरिष्वङ्गं प्राप्य तत्तद् नामरूपः भवति
इति श्रुत्यन्तरे उक्तम्। यदा सुप्तः स्वप्नं न कथञ्चन पश्यति, यदा सुप्तः स्वप्नं न कथञ्चन पश्यति नाम स्वप्नान्तं गतवान्, जाग्रत् स्वप्न सुषुप्ति मूर्छा इति अवस्थात्रयं वर्तते। तत्र स्वप्नानन्तरं का दशा वर्तते? सुषुप्तिदशा। स्वप्नं न कथञ्चन पश्यति, अतः अस्मिन् प्राण एव एकधा भवति, सः प्राणे एव एकधा भवति। प्राणशब्दवाच्ये परमात्मनि एकधा भवति, परमात्मनि लीनो भवति। तस्माद् आत्मनः प्राणः अस्मिन् प्राण एव एकधा भवति तस्य एवं तस्माद् आत्मनः प्राणाः यथा एतनं विप्रतिष्ठन्ते, तस्माद् आत्मनः प्राणाः नाम परमात्मनः प्राणाः जीवाः यथा एतनं विप्रतिष्ठन्ते, यथा आयतनानुसारेण विप्रतिष्ठन्ते, तत्र प्रस्थानं कुर्वन्ति। यस्मात् आयतनात् एते आत्मानः आगताः तदनुसारेण तत्र गच्छन्ति अर्थात्। तथा तैः व्याघ्रो वा सिंहो वा वृको वा वराहो वा दक्षो वा वृषभो वा यद्यद्भवन्ति तदा भवन्ति इति छान्दोग्ये उक्तमर्थिते। तत्र ते इह सुषुप्तेः परात् व्याघ्रो वा सिंहो वा वृको वा वराहो वा, वृकः नाम ज्ञायते वा? द्रविडभाषायाम् ओना इति उच्यते। वृको वा वराहो वा दंशो वा मशको वा यद्यद्भवन्ति तदा भवन्ति, यद्यद् आसीत् तथैव ते भविष्यन्ति भवन्ति इति। तत्र सुषुप्तेः प्राक् ये प्राणिनः यथा यथा आसन् तथैव पुनः भवन्ति इत्यर्थः। एवञ्च किमायाति सुषुप्तिकाले नामरूपपरिष्वङ्गः नासीत् इत्यत्र एताः श्रुतयः प्रमाणम्। तैः व्याघ्रो वा सिंहो वा इत्यस्य एवं व्याख्यानम् उपनिषद्भाष्ये सुषुप्तेः उत्थिताः प्रजाः स्वापात् पूर्वं यद्यद्भवन्ति ये अभवन् ते आभवन्ति आगत्य भवन्ति। सुषुप्तेः प्राक् व्याघ्राभिमाने स्थितः सुषुप्त्यनन्तरमपि व्याघ्रोऽहमित्यभिमन्यमान एव भवति इत्यर्थः। तथा सुषुप्तं जीवं प्राज्ञेन आत्मना सम्परिष्वक्तः इति च वदति। सुषुप्तं जीवं प्राज्ञेन आत्मना सम्परिष्वक्तः इति च वदति। श्रुतिः एवं वदति, सुषुप्तं जीवम् अधिकृत्य प्राज्ञेन आत्मना सम्परिष्वक्तः इत्यपि वदति। नाम सुषुप्तिकाले भगवती लयः वर्तते इति श्रुत्यन्तरेऽपि प्रतिपादितं वर्तते। पूर्वं तथा समानप्रकरणे नामरूपपरिष्वङ्गा भावेन
प्राज्ञेनैव परिष्वङ्गात् प्राज्ञेनात्मना सम्परिष्वक्तः न वाक्यं किञ्चन वेदनान्तरम् इत्युच्यते इत्युक्तम्। इदानीं तथा सुषुप्तं जीवं प्राज्ञेनात्मना सम्परिष्वक्तः इति च वदति इति वर्तते। तत्र पौनरुक्तं वर्तते किल, पूर्वम् उक्तमेव किल, पुनः उच्यते इति प्रश्नः भवेत्, इति प्रश्नः भवति। तत्र पूर्वं किम् उक्तम् इति चेत् पूर्वं नामरूप परिष्वङ्ग अभावः उक्तः। प्रलयकाले इव सुषुप्तिकालेऽपि नामरूप परिष्वङ्गाभावः पूर्वं प्रतिपादितः समानप्रकरणे श्रुत्यन्तरेण। इदानीं तु किम् उच्यते, श्रुत्यन्तरे स्पष्टम् अभिधीयते इत्यारभ्य सुषुप्तिकाले तत्र भगवती लयः, लयात् पूर्वं लयात् पूर्वं यादृश अभिमानः स एव अभिमानः जागरदशायां पुनः भवति इति प्रतिपादनार्थं श्रुत्यन्तराणि उपात्तानि। तत्र सुषुप्तिकाले हि नामरूपे विहाय सता सम्परिष्वक्तः पुनरपि जागरदशायां नामरूपे परिष्वज्य तत्तन् नामरूपो भवति इति श्रुत्यन्तरे तत्र अभिधीयते इत्युक्तं किल। तत्र पुनरपि जागरदशायां नामरूपे परिष्वज्य तत्तन् नामरूपो भवति इत्यत्र विषये कौशीतकी उपनिषत् छान्दोग्य उपनिषच्च तत्र उपात्ते। यथा सुप्तस्वप्नं न कथञ्चन पश्यति तस्मादात्मनः प्राणाः यथा इदं प्रतिष्ठन्ते कैः व्याघ्रो वा सिंहो वा मृगो वा इत्यादिकं श्रुत्यन्तरं कस्मिन् अंशे प्रमाणतया उपात्तम् इति चेत् पुनरपि जागरदशायां नामरूपे परिष्वज्य तत्तन्नामरूपो भवति इति कथनार्थम् उपात्ते इमे उपनिषदौ। सुषुप्तिकाले परिष्वङ्गः भवति इत्यत्र सुषुप्तं जीवं प्राज्ञेन आत्मना सम्परिष्वक्तः इति उदाहरणम्। सुषुप्तिकाले परिष्वङ्गः भवति इत्यत्र श्रुतिः इयं प्राज्ञेन आत्मना सम्परिष्वक्तः इति च वदति। सुषुप्तिकाले परिष्वङ्ग प्रदर्शनार्थं श्रुतिः इयं परिष्वङ्गः सदा परिष्वङ्गः नामरूप परिष्वङ्गाभावः समीचीनं। सुषुप्तिकाले नामरूप परिष्वङ्गाभावः पुनः नामरूप परिष्वङ्गाभावः एकः विषयः। त्रयः विषयाः सुषुप्तिकाले वक्तव्याः। सुषुप्तिकाले भगवता परिष्वङ्गः एकः विषयः। सुषुप्तिकाले नामरूप परिष्वङ्गाभावः अपरः विषयः। सुषुप्तिकालात् निष्क्रान्तस्य पुनः नामरूप परिष्वङ्गः इति त्रयः विषयाः। अत्र यदा सुप्तस्वप्नं न कथञ्चन पश्यति अथवा अस्मिन् प्राण एव एकधा भवति इति सुषुप्तिकाले नामरूप परिष्वङ्गाभावः उक्तः। कैः व्याघ्रो वा इत्यत्र पुनः नामरूप परिष्वङ्गः भवति इति प्रमाणम्। सुषुप्तिकाले भगवता सम्परिष्वक्तायं वर्तते इत्यत्र प्रमाणं प्राज्ञेन आत्मना सम्परिष्वक्ता इति। अतः पौनरुक्तं तु अत्र नास्ति। तथा भाष्ये तथा अस्ति।
सुषुप्तिकाले हि नामरूपे विहाय सता सम्परिष्वक्तः इत्यस्ति किल। सता सम्परिष्वक्तः इत्यंशस्य प्राज्ञेन आत्मना सम्परिष्वक्तः इति वाक्यं प्रमाणम्। तस्मात् सच्छब्दवाच्यः परं ब्रह्म सर्वज्ञः परमेश्वरः पुरुषोत्तम एव। तदाह वृत्तिकारः तथा सौम्य तदा सम्पन्नो भवति इति। तथा सौम्य तदा सम्पन्नो भवति इति सम्पत्ति असम्पत्तिभ्याम् एतद् अध्यवसीयते प्राज्ञेन आत्मना सम्परिष्वक्त इति च आह इति। एतत् सर्वं वृत्तिवाक्यम्। तथा सौम्य तदा सम्पन्नो भवति इति सम्पत्ति असम्पत्तिभ्याम् एतद् अध्यवसीयते। सम्पत्ति असम्पत्तिभ्याम् यदा सम्पत्तिः भवति असम्पत्तिश्च भवति ताभ्यां किम् अध्यवसीयते? अयं प्राज्ञेनैव सम्पत्ति असम्पत्तिभ्याम् इत्यस्य एवमर्थः तथा सौम्य तदा सम्पन्नो भवति इत्युक्तम्। अनन्तरम् असम्पत्तिः अत्र उक्ता। असम्पत्तिः उक्ता कुत्र? सत आगम्य न विदुः सत आगच्छामः इति उभयमपि उक्तम्। सति सम्पद्य न विदुः सति सम्पद्यामः इति, सत आगम्य न विदुः सतः आगच्छामः इति उभयमपि अत्र उच्यते। सम्पत्ति असम्पत्तिभ्याम् अतः कारणे एव लयः भवति, कारणादेव निष्क्रान्तिर्भवति। यत्र लयः तस्मादेव निष्क्रान्तिः भवति। कारणे लयः भवति अन्यस्माद् आगच्छति इति नास्ति। सम्पत्ति असम्पत्तिभ्याम् एतद् अध्यवसीयते प्राज्ञेन आत्मना सम्परिष्वक्त इति च आह। एतद् अध्यवसीयते प्राज्ञेन आत्मना सम्परिष्वक्ता इति च श्रुतिः आह। श्रुतिं प्रमाणयति इति च आह। प्राज्ञेन आत्मना सम्परिष्वक्तः इति च इति हि श्रुतिः आह। श्रुतिः स्पष्टमेव आह इति। अतः श्रुतिः प्रधानेन सम्परिष्वक्तः इति नाह, प्राज्ञेन आत्मना सम्परिष्वक्तः इति च आह। एतद् अध्यवसीयते। एतद् अध्यवसीयते किम् अध्यवसीयते इति चेत् किम् अध्यवसीयते? ब्रह्मकारणत्वमेव अध्यवसीयते। ब्रह्मकारणत्वमेव अध्यवसीयते। इतश्च प्रधानं प्रतिसामान्यात् तत्र तदा हेति तत्र श्रुतप्रकाशिकायां पश्यन्तु। तदा हेति सम्पत्ति असम्पत्तिभ्यामिति सति सम्पद्य न विदुः सति सम्पत्स्यामः इति तथागम्य न विदुः तथा आगच्छामः इत्युक्ताभ्याम् सम्पत्ति निर्गमाभ्याम् इत्यर्थः। यद्वा परमात्मनि सम्पत्त्या अन्यत्र असम्पत्त्या चेत्यर्थः। स्वाप्ये शब्देन असम्पत्तिरपि अभिप्रेयते इति वृत्तिकारस्य भावः। स्वाप्ययः स्वस्मिन् अप्ययः लयः लयः इव लयाभावोऽपि उक्तः। स्वस्मिन् लयः अन्यत्र अलयः। लय अलयाभ्यां किं ज्ञायते? परमात्मना एव कारणत्वम्। एतत् परब्रह्मकारणत्वम् इत्यर्थः। गतिसामान्यादिति सूत्रम्। गतिः इत्यस्य प्रवृत्तिः इत्यर्थः। प्रवृत्तिर्नाम शब्दस्य बोधनव्यापारः। गतिर्नाम प्रवृत्तिः। प्रवृत्तिर्नाम प्रदिष्टावृत्तिः। शब्दस्य बोधनाख्यव्यापारः। आत्मा वा इदमेव एव अग्र आसीत् नान्यत् किञ्चन मिषत् सईक्षत लोकान् सृजै इति सैमान् लोकान् असृजत तस्माद्वा एतस्माद् आत्मा आकाशसम्भूतः आकाशाद्वायो वायोरग्निः अग्नेराप अभ्यपृथिवी। पूर्ववाक्यम् ऐतरेयकवाक्यम्। इदं वाक्यं तैतरीयकवाक्यम्।
तस्य हवा एकस्य महतो भूतस्य निश्वसितम् एतद् यद् ऋग्वेदः यजुर्वेदः इति बृहदारण्यकवाक्यम् एतत् सर्वमपि सृष्टिवाक्यम् सृष्टिवाक्यानां या गतिः प्रवृत्तिः तत् सामान्या तत् बोधनव्यापारः अत्रापि समानः वर्तते बोधनव्यापारः अत्रापि समानः वर्तते यादृशबोधनं तत्र वर्तते तादृशबोधनम् अत्रैव वर्तते तत्र तावत् जगत्कारणत्वेन प्रधानं नोक्तं सईक्षाञ्चक्रे आत्मा आकाशसम्भूतः इत्यादौ प्रधानस्य कारणत्वं तु नोक्तं किल कुत्रचित् आत्मशब्दः वर्तते अन्यत्र तावत् महतो भूतस्य इति महद्भूतशब्दः वर्तते स शब्दः अपि प्रधानपरः नास्ति मया पूर्वमेव भवतां सविधे उक्तं बहुवारं भूतशब्दः चेतनपरः एव यदि अचेतनवाचपदसौधिव्याहारः न भवति चेत् अन्या स्थितिः तेषु च सर्वेषु सर्वेश्वरः कारणम् अवगम्यते तस्मात् अत्रापि सर्वेश्वर एव कारणमिति निश्चीयते इतश्चन प्रधानं श्रुतत्वाच्च इति पूर्वं किमुक्तं गतिसामान्यादि सूत्रे एतत् प्रकरणे सृष्टिप्रकरणे यानि वाक्यानि तेषां या गतिः प्रवृत्तिः तत्सामान्यम् अत्र उपलभ्यते श्रुतत्वाच्च इत्यस्य अर्थः अस्यामेव उपनिषदि सच्छब्दवाच्यस्य आत्मत्वेन नामरूपयोर्व्याकृतत्वं सर्वज्ञत्वं सर्वशक्तित्वं सर्वाधारत्वं अपरमात्मत्वादिकं सत्यकामत्वं सत्यसङ्कल्पत्वं च अनेन जीवेन आत्मनानुप्रविश्य इत्यादिभिः श्रुतिभिः प्रतिपादितं वर्तते अयम् आशयः समानप्रकरणे अन्यासु शाखासु अन्येषु वाक्येषु या प्रवृत्तिर्वर्तते तादृशी प्रवृत्तिः बोधनम् अस्मिन्नपि छान्दोग्योपनिषद्वाक्ये वर्तते इति कृत्वा तत्र प्रधानस्य जगत्कारणत्वं नास्ति इति श्रुतत्वाच्च इतरेण किम् उच्यते अस्यामेव हि उपनिषदि प्रधानस्य जगत्कारणत्वाभावसाधकानि बहूनि वाक्यानि वर्तन्ते बहवो धर्माः अस्याम् उपनिषदि प्रधानस्य जगत्कारणत्वाभाव व्याप्याः प्रतिपादिताः प्रधाने जगत्कारणत्वाभाव साधकाः प्रधाने जगत्कारणत्वाभाव साधकाः बहवो धर्माः अस्यामेव उपनिषदि प्रतिपादिताः के ते धर्माः सच्छब्दवाच्यस्य आत्मत्वेन नामरूपयोर्व्याकर्तृत्वम् इति अस्ति अनेन जीवेन आत्मनानुप्रविश्य नामरूपे व्याकरवाणी श्रुतिः सर्वज्ञत्वम् अत्र उक्तमस्ति सन्मूला सौम्येवा सर्वाः प्रजाः सदायतनाः सत्प्रतिष्ठाः ऐतदात्म्यमिदं सर्वं तत्सत्यं सा आत्मा इति श्रुतिद्वयं सच्छब्दवाच्यस्य अन्तर्यामित्वघटितकारणत्वं सदायतनाः इत्यत्र अन्तर्यामित्वघटितकारणत्वम् उच्यते स्थितिकारणत्वम् उच्यते अपि च ऐतदात्म्यमिदं सर्वम् इत्यत्र आत्मत्वम् उच्यते एवञ्च आत्मत्वेन नामरूपयोर्व्याकृतत्वम् इत्यत्र एताः श्रुतयः प्रमाणम् एताः श्रुतयः तत्र भवन्ति प्रमाणत्वेन उदाहृताः यच्चास्येहास्ति यच्च नास्ति सर्वं तदस्मिन् समाहितम् अस्मिन् कामाः समाहिताः इति तत्र यच्च अस्य इह अस्ति अस्य उपासकस्य इह यत् भोग्यजातम् अस्ति
यच्च नास्ति यच्च भोग्यजातं मनोरथमात्रं वर्तते। वस्तुतः अस्य नास्ति, तत्सर्वम् अस्मिन् दहराकाशे समाहितं, दहराकाशे वर्तते। नाम सर्वेपि कामाः, काम्यमाणाः अंशाः, भोग्यपदार्थाः दहराकाशे वर्तन्ते इत्यर्थः। सत्यकामत्व प्रतिपादने इदं वाक्यम् उपयुज्यते। वयं तु न सत्यकामाः, स तु सत्यकामः। यच्चास्ति अस्ति यच्च नास्ति सर्वं तदस्मिन् समाहितम् इत्युक्तम्। तस्मिन् कामाः समाहिता इति श्रुतिः। एष आत्मा अवगतपात्मा वज्रोऽयमुक्तिर्विशोकः विजिगत्सः अभिपासः सत्यकामः सत्यसङ्कल्पः इति। अत्र पश्यन्तु, सर्वज्ञत्वं, सर्वशक्तित्वं, सर्वाधारत्वम्, अवगतपात्मत्वादिकं सत्यसङ्कल्पत्वं सत्यकामत्वम् इत्युक्तम्। सत्यसङ्कल्पत्वम् अपगतपात्मश्रुतौ अस्ति, अपगतपात्मत्वमपि अस्ति, सत्यकामत्वमपि अत्र अस्ति। सत्यकामत्वं नाम नित्यविभूतिविशिष्टत्वम् इति व्यासार्ये व्याख्यातम् इति। अनन्तरं सर्वाधारत्वं सदायतनाः इत्यनेन उक्तम्। सर्वज्ञत्वप्रतिपादकश्रुतिः तावत्र उक्ता चेत् तत् आर्थिकम्। एतादृशकर्ता सर्वज्ञः एव भविष्यति, सः सर्वशक्तिरेव भविष्यति। सर्वशक्तित्वम् इच्छास्ति अस्ति यच्च नास्ति सर्वं तदस्मिन् समाहितम् इत्यनेन सर्वशक्तित्वमपि वक्तुं शक्यते। सर्वं भोग्यजातं तस्य अधीनमस्ति इत्युक्तौ सः सर्वशक्तिः किल। तथा श्रुत्यन्तराणि न तस्य कश्चित् पतिरस्ति लोके न चेशिता नैव च तस्य लिङ्गम् परास्य सकारणं करणाधिपाधिपः न चास्य कश्चित् जनिता न चाधिपः। तत्र पतिः नाम तस्य शेषी कोऽपि नास्ति। पतिशब्दः शेषीपरतया व्याख्यातः पितृप्रकाशिकाचार्यैः पूर्वमेव। ईशिता तस्य नियन्ता कोऽपि नास्ति, तस्य न लिङ्गम् इत्यस्ति। लिङ्गशब्दस्य अर्थः पूर्वमेव उक्तः, शरीरमिति व्याख्यातं सुप्रकाशिकायां। तस्य लिङ्गमपि नास्ति। सकारणं करणाधिपस्य जीवस्य अधिपः न चास्य कश्चित् जनिता न च अधिपः। सर्वाणि न चास्य कश्चित् जनिता न च अधिपः इति उपपादकम्। पूर्वमेव तस्य ईशिता कश्चित् नास्ति इत्युक्तं किल, पुनः अधिपः इति कुतः उच्यते। सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अभिवदन् यदास्ते। सर्वाणि वस्तूनि विचित्य धीरः नामानि च कृत्वा अभिवदन् यदास्ते। वदन् वर्तते, अभिवदन् आभिमुख्येन अयं घटः अयं पटः इति वदन् सः आस्ते। अन्तःप्रविष्टशास्त्राजनानां विश्वात्मानं परायणं पतिं विश्वस्यात्मेश्वरम्। आत्मेश्वरं नाम अनन्याधीशः इत्यर्थः। यच्च किञ्चित् जगत्यस्मिन् दृश्यते श्रूयतेऽपि वा, यच्च किञ्चित् जगति अस्मिन् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः सः भगवान् तत्र अन्तर्बहिश्च व्याप्य तिष्ठति। लोके यद्यद् वर्तते अन्तः वा बहिर्वा वर्तते तत्सर्वं व्याप्य जगति यद्यद् दृश्यते श्रूयते प्रमाणप्रतिपन्नं यद्यद् वर्तते तत्र सर्वस्मिन् सः अन्तर्बहिश्च व्याप्य तिष्ठति। एष सर्वभूतान्तरात्मा अपहतपात्मा दिव्यो देव एको नारायणः वाक्यम् इत्यादीनि। तस्मात् जगत्कारणवादिवाक्यं न प्रधानादिप्रतिपादनयोग्यम्। अतः सर्वज्ञः सर्वशक्तिः सर्वेश्वरः निरस्तनिखिलदोषगन्धः अनवधिकादशे असङ्ख्येयकल्याणगुणगणौघमार्णव पुरुषोत्तमः नारायण एव निखिलजगदेककारणं जिज्ञास्यं ब्रह्मेति स्थितम्।
अनवधिकातिशय असंख्येय कल्याण गुण गणौघ महार्णवः पुरुषोत्तमः नारायण एव निखिल जगदेक कारणं जिज्ञास्यं ब्रह्मेति सिद्धम्। अतएव निर्विशेष चिन्मात्र ब्रह्मवादोऽपि सूत्रकारेण आभिश्रुतिभिः निरस्तो वेदितव्यः। अतएव निर्विशेष चिन्मात्र ब्रह्मवादोऽपि सूत्रकारेण आभिश्रुतिभिः निरस्ता वेदितव्यः। सूत्रकारः किं कृतवान्? ईक्षतेर्नाशब्दम्। अतएव भगवता ईक्षतेर्धातोः श्रवणादित्युक्तम्। ईक्षणादित्य अर्थवर्णनं न कृतम्। धातोः श्रवणं मुख्यमत्र। शब्दविशिष्ट अर्थः एव अत्र हेतुतया उक्तः। पारमार्थिक मुख्य ईक्षणादि गुणयोगी जिज्ञास्यं ब्रह्म इति स्थापनात् पारमार्थिकं यत् मुख्यं ईक्षणं पारमार्थिकं मुख्यं यत् ईक्षणम् अनन्तरम् आदिशब्देन मोक्षप्रदत्वं तन्निष्ठस्य मोक्षोपदेशादित्यस्ति तन्निष्ठस्य मोक्षोपदेशादित्यस्ति किल मोक्षप्रदत्वादिगुणयोगी जिज्ञास्यं ब्रह्मेति स्थापनात् निर्विशेषवादैः साक्षित्वमपि अपारमार्थिकम् वेदान्तवेद्यं ब्रह्म जिज्ञास्यतया प्रतिपाद्यम् तच्च चेतनमिति ईक्षतेर्नाशब्दम् इत्यादिभिः श्रुतिभिः प्रतिपाद्यते। वेदान्तवेद्यं ब्रह्म जिज्ञास्यतया प्रतिपाद्यम्। वेदान्तवेद्यं नाम वेदार्थस्तु शास्त्रार्थः। वेदार्थविचारः अत्र क्रियते मीमांसायां। तत्र वेदार्थः द्विविधः कर्म ब्रह्म च। कर्म तु पूर्वं विचारितं। ब्रह्मरूपं यद् वेदान्तवेद्यं तद् जिज्ञास्यतया प्रतिज्ञातं प्रथमसूत्रे। तच्च चेतनं तच्च नाम जिज्ञास्यं ब्रह्म चेतनम् इति ईक्षतेर्नाशब्दम् इत्यादिभिः सूत्रैः प्रतिपाद्यते। चेतनत्वं नाम चैतन्यगुणयोगः। अतः ईक्षणगुणविरहिणः प्रधानतुल्यत्वमेव। यदि ईक्षणगुणः ब्रह्मणि न स्वीक्रियते तर्हि प्रधानस्य जगत्कारणत्वम् उच्यताम्। भवतापि अद्वैतिना चेतनस्यैव जगत्कारणत्वम् अस्मिन् सूत्रे स्थाप्यते, परन्तु तत्र वाक्यद्वयं तैः उच्यते। ईक्षतेर्नाशब्दम् इत्यत्र ईक्षतेः न अशब्दं हि तत् इति वाक्यद्वयं तैः वर्णितम्। अस्माभिस्तु अशब्दं न जगत्कारणवादिवाक्यप्रतिपाद्यम्। अशब्दं न जगत्कारणवादिवाक्यप्रतिपाद्यम्। ईक्षतेर्धातोः श्रवणम् इति अस्माभिः उक्तम्। तर्हि पक्षसाध्यनिर्देशः कथं भवति? अशब्दं न जगत्कारणवादिवाक्यप्रतिपाद्यम् ईक्षतेर्धातोः श्रवणात् इत्यस्ति किल। ईक्षतेर्धातोः श्रवणात् श्रूयमाणईक्षणात् श्रूयमाण तत्शब्दवाच्य संबंधी व्यापार विशेष अभिधायिनः ईक्षतेर्धातोः श्रवणात् प्रमाणान्तर प्रतिपन्नस्य प्रधानस्य शास्त्रवेद्यत्वं न संभवति सूचनाय अशब्दशब्दप्रयोगः। मया तेभ्यः उक्तम्। अशब्दम् इति कुतः उक्तम्? प्रधानमित्येव वक्तव्यं किल चेत् तत्तु शब्दे प्रमाणं न भवति इति अर्थो वा शब्दप्रमाणमेव न भवति इति वा अर्थः स्वीक्रियताम्। तत्र शब्दैकसमधिगम्यत्वं यत्र नास्ति तस्य शास्त्रीयत्वादिकम् आक्षेपः इति नास्ति।
सूचनं क्रियते। इयमपि अधिका युक्तिः, इयमपि अधिका युक्तिः। अत्र यद्यपि अत्र यद्यपि सूत्रेण इदमेव लभ्यते, ईक्षतेर्धातोः श्रवणात् तच्छब्दवाच्यसम्बन्धि व्यापाराभिधायिनः ईक्षतेर्धातोः श्रवणादित्येव अर्थः। परन्तु अनुमानं कथं वक्तव्यं चेत् सच्छब्दवाच्यं न प्रधानम् ईक्षणवत्वात् इत्येव अनुमानम् अत्र विवक्ष्यते। किञ्च निर्विशेष प्रकाशमात्र ब्रह्मवादे तस्य प्रकाशत्वमपि दुरुपवादम्। निर्विशेष प्रकाशमात्र ब्रह्मवादः इति स्वीक्रियते, प्रकाशत्वमपि ब्रह्मणा वक्तुं न शक्यते। पूर्वं चैतन्यं निर्विशेषे न भवति इत्युक्तम्। प्रकाशो हि नाम स्वस्य परस्य च व्यवहार योग्यताम् आपादयन् वस्तुविशेषः। प्रकाशक इत्यपि उच्यते, प्रकाशः इत्यपि उभयथापि प्रयुज्यते। प्रकाशो हि नाम स्वस्य परस्य च व्यवहारयोग्यताम् आपादयन् वस्तुविशेषः। निर्विशेषस्य वस्तुनः तदुभयरूपत्वाभावात् घटादिवत् अचित्वमेव। निर्विशेषस्य वस्तुनः तदुभयरूपत्वं वक्तुं न शक्यते इति कृत्वा घटादिवत् अचित्वमेव भवति। तदुभयरूपत्वाभावेपि तत् क्षमत्वमस्ति चेत् तत्र वदति निर्विशेषस्य वस्तुनः तदुभयरूपत्वं नास्ति चेदपि तत् क्षमत्वमस्ति, प्रकाशनक्षमत्वं। तत्र स्वस्य परस्य च व्यवहारयोग्यतापादन क्षमत्वमस्ति, आपादकत्वं नास्ति चेत् तत् क्षमत्वमस्ति चेत्, क्षमत्वं नाम सामर्थ्यमेव किल, सामर्थ्यगुणयोगः यदि स्वीक्रियते तर्हि निर्विशेषवादः परित्यक्तः भवति। किञ्च प्रकाशत्वं नाम स्वस्य परस्य च व्यवहारयोग्यतापादकत्वं तत् निर्विशेषस्य वस्तुना न भवति। तत् क्षमत्वमस्ति इत्युक्तावपि तद् सोऽपि कश्चित् गुणविशेष एव निर्विशेषत्वभङ्गः भविष्यति। अथ श्रुतिप्रामाण्यात् अयमेको विशेषः अभ्युपगम्यते चेत् तर्हि श्रुतिप्रामाण्यादेव तत एव श्रुतिप्रामाण्यादेव सर्वज्ञता, सर्वशक्तित्वं, सर्वेश्वरत्वं, सर्वकल्याणगुणाकरत्वं, सकलेः प्रत्यनैकता इत्यादयः सर्वे अभ्युपगन्तव्याः। किञ्च शक्तिमत्वं नाम कार्यानुगुण कार्यविशेष अनुगुणत्वम्। शक्तिः इत्युक्तौ कार्यविशेषनिरूपिता कश्चित् धर्मः। कार्यविशेषनिरूपितः शक्तिर्नाम कार्यविशेषनिरूपितः कश्चित् धर्मः कार्यानुगुण्यम् इत्युच्यते। कार्यविशेष आनुगुण्यमेव शक्तिरित्युच्यते। तर्हि कार्यविशेषनिरूपणम् यदि न भवति तर्हि क्षमत्वं, सामर्थ्यमपि उपादयितुं न शक्यते। कार्यविशेषः निष्प्रमाणकश्चेत् तदेकनिरूपणीयशक्तिमत्वमपि निष्प्रमाणकं भवेत्। तथा च चैतन्यगुणयोगः उच्यते चेत् निर्विशेषत्वभङ्गः। प्रकाशत्वम् अपि वक्तुं न शक्यते। प्रकाशनक्षमत्वं स्वीक्रियते चेदपि निर्विशेषत्वभङ्गः। श्रुतिप्रामाण्यात् अयमेकः विशेषः स्वीक्रियते इत्युच्यते चेदपि सर्वेपि श्रुतिप्रामाण्यादिविशेषाः स्वीक्रियन्ताम् श्रुत्युक्ताः इति दोषः। किञ्च सर्वशक्तित्वम् अथवा प्रकाशनसामर्थ्यं स्वीक्रियते चेत् सामर्थ्यं कार्यविशेषैकनिरूपणीयम्। कार्यविशेषस्य अस्वीकारेण शक्तिः कथम् उपपादयितुं शक्यते इत्युक्त्वा निर्विशेषवस्तुवादिनः वस्तुत्वमपि निष्प्रमाणम् इत्युक्तम्। प्रत्यक्ष अनुमान आगम स्वानुभवाः सविशेषगोचराः इति पूर्वमेव उक्तम्। प्रत्यक्ष अनुमान आगम स्वानुभवाः सर्वेपि सविशेषगोचराः इति प्रथमतः एव प्रारम्भे
निर्विशेषवस्तुनि प्रमाणं नास्ति निर्विशेषविषयत्वात् सर्वेषां सर्वप्रमाणानाम् इति ग्रन्थेन प्रत्यक्ष अनुमान आगम स्वानुभवः एतादृशग्रन्थाः तावत् भाष्यकारस्य प्रमाणत्रैविध्ये आस्था इति सूचयन्ति प्रत्यक्ष अनुमान आगम इति प्रमाणत्रयमे उक्तम् स्वानुभवस्तु वर्तते एव स्वप्रकाशः एव स्वानुभवशब्देन उक्तः तस्मात् विचित्रचेतनचेतनात्मकजगद्रूपेण बहुस्याम् इति ईक्षणक्षमा पुरुषोत्तम एव जिज्ञास्याः इति सिद्धम् एवं तत्र ईक्षत्यधिकरणस्य उपपादनं कृतमस्ति इतः परम् आनन्दमयाधिकरणं दृश्यते आनन्दमयाधिकरणे कः विषयः इति चेत् तैत्तिरीये आनन्दवल्ली वर्तते किल आनन्दवल्ली मुख्यतया विषयः तत्र चेतनविलक्षणत्वं ब्रह्मणः प्रतिपाद्यते पूर्वम् अचेतनविलक्षणत्वं जगत्कारणस्य ब्रह्मणः उक्तम् इदानीं संसारीभूतः चेतनः असंसारीभूतः चेतनः मुक्तः नित्यो तत्र उभयविधचेतना जगत्कारणं भिन्नम् इति प्रतिपाद्यते अचेतनवैलक्षण्यं जगत्कारणे वक्तुं पूर्वाधिकरणं चेतनवैलक्षण्यं जगत्कारणे वक्तुम् इदम् अधिकरणम् अस्मिन् अधिकरणे पूर्वपक्षी न साङ्ख्यः अस्मिन् अधिकरणे पूर्वपक्षी अद्वैती इति उत्तमस्वाभिः लिखितमस्ति भाष्यार्थदर्शने एवं जिज्ञासितस्य ब्रह्मणः चेतनभोग्यभूत जडरूप सत्त्वरजस्तमोमय प्रधानात् व्यावृत्तिः उक्ता अनन्तराधिकरणसङ्गतिः उच्यते इदानीं कर्मवश्यात् त्रिगुणात्मक प्रकृत संसर्ग निमित्त नानाविध अनंत दुःख सागर निमज्जनेन अशुद्धास्ते समस्तास्तु इति श्रीविष्णुपुराण श्लोकमाश्रित्य भाष्यकारैः जिज्ञासारूपेण अशुद्धास्ते समस्तास्तु इति तत्र अशुद्धत्वं कथं कर्मवश्यत्वात् त्रिगुणात्मक प्रकृति संसर्ग निमित्त नानाविध अनंत दुःख सागर निमज्जनेन अशुद्धा शुद्धाच्च प्रत्यगात्मनः अन्यत् निखिलहेय प्रत्यनेक निर्दिशयानन्दं ब्रह्मेति प्रतिपाद्यते अत्र प्रश्नः चेतनवैलक्षण्यं किमर्थं उपादनीयं यथा प्रधानस्य जगत्कारणत्वं नास्ति इत्युक्तं तथा चेतनस्यापि जगत्कारणत्वं नास्ति इति वक्तुं शक्यते किल किमर्थमिदम् अधिकरणम् इति चेत् पूर्वपक्षी मन्यते भोः प्रधानस्य जगत्कारणत्वं मास्तु जीवस्तु चेतनः किल चेतनस्य जगत्कारणत्वे तु औचित्यं वर्तते इति कृत्वा तस्य जगत्कारणत्वमस्तु अचेतनापेक्षया चेतनस्य प्रसिद्धिः न्यूना
वयं सर्वे अचिन्तपदार्थेन पश्यामः, तथापि परमात्मापेक्षया प्रसिद्धिस्तु अधिका चलति। अहम् अहम् इति सर्वेपि आत्मानम् अनुभवन्ति व्यवहरन्ति च। एवञ्च परमात्मापेक्षया प्रसिद्धतरः जीवः जगत्कारणं भवतु इति वक्तुं शक्यते। आनन्दमयोऽभ्यासात् इति सूत्रम् तत्र उक्तम्। तैत्तरीयः अधीयते स वा एष पुरुषोन्नरमयः इति प्रकृत्य तस्माद्वा एतस्मात् विज्ञानमयः पुण्योत्तर आत्मा आनन्दमयः इति। वस्तुतः कारणवाक्यमेव अत्र विचारणीयम्। स वा एष पुरुषोन्नरसमयः इति तु कारणवाक्यं नास्ति। तस्माद्वा एतस्मादात्मना आकाशसम्भूतः इत्येव कारणवाक्यं। तदुपरि स वा एष पुरुषोन्नरसमयः इति अस्ति। कुतः भाष्यकारेण तद्वाक्यं नोपात्तम् इति चेत् आत्मशब्दव्याख्यानं कर्तुमिच्छति। कुत्र आत्मशब्दः वर्तते? आत्माकाशसम्भूतः इत्यत्र यः आत्मशब्दः सः आत्मशब्दः शरीरप्रतिसम्बन्धी जीवपर एव इति कथनीयं चेत् पञ्चकोशप्रकरणे गन्तव्यम्। तत्रैव शारीरात्मा इति शरीरप्रतिसम्बन्धित्वेन आत्मा उक्तः। अतः आत्मनाकाशसम्भूतः इत्यत्र आत्मशब्दस्य जीवपरत्वमेव इति व्याख्यातुं पञ्चकोशप्रकरणे अवतीर्णं भाष्यकारैः। अयम् आनन्दमयः बन्धमोक्षभागिनः प्रत्यगात्मनः जीवशब्दाभिलपनीयात् अन्यः परमात्मा उत स एव इति। अथ किञ्चित् स्वारस्यं बन्धमोक्षभागिनः इत्यस्ति। बन्धमोक्षभागी कः? संसारी। तर्हि मुक्तात्मनः भेदः अत्र न विवक्षितो वा इति चेत् बन्धमोक्षभागित्वम् इत्यनेन उभावपि विवक्षितः। जीवोऽपि मुक्तोऽपि बन्धमोक्षभागी एव। पूर्वं बद्धः आसीत्। बन्धमोक्षभागिनः इति कथनेन शुद्धजीवोऽपि स्वीकृतः। सोऽपि बन्धमोक्षभागी किल। पूर्वं तस्य बन्धः आसीत्। तर्हि नित्यः कथं दृश्यते इति चेत् अस्मिन् अधिकरणे नित्यस्य विषये कुत्रापि नोक्तम्। कुतः नित्यस्य विषये नोक्तम् इति चेत् नित्यस्य विषये पूर्वपक्षी न मन्यते। नित्यसूरयः इति केचित् सन्ति इत्यत्र पूर्वपक्षिणः अभिमतिरेव नास्ति। वयमेव सदा पश्यन्ति सूरयः इति सदा पश्यत् अनेकद्रष्टृविशिष्टस्थानं किञ्चित् उच्यते इति वदामः। अत एव तत्र नित्यसूरयः इति केचित् सन्ति इति अस्माकं सिद्धान्ते स्वीक्रियते। तत्र सन्देहः त्रिमयम् आनन्दमयः बन्धमोक्षभागिनः प्रत्यगात्मनः जीवशब्दाभिलपनीयात् अन्य परमात्मा उत स एव किं युक्तं प्रत्यगात्म किं युक्तं प्रत्यगात्मेति कुतः तस्य एव शारीर आत्मा इति आनन्दमयस्य शारीरस्य श्रवणात् शारीरो हि शरीरसम्बन्धी जीवात्मा शारीरत्वं
एका युक्तिः आनन्दमयाधिकरणं प्रसिद्धेषु अधिकरणेषु अन्यतमं समन्वयाधिकरणम् आनन्दमयाधिकरणं प्रकृत्यधिकरणं आरम्भणाधिकरणम् एतानि अधिकरणानि अत्यन्तं मुख्यानि परमतनिराकरणं तत्र बहु वर्तते अस्मिन् अधिकरणे अद्वैतखण्डनं बहु वर्तते ननु च जगत्कारणतया प्रतिपादितस्य ब्रह्मणः सुखप्रतिपत्त्यर्थम् अन्नमयादीन् अनुक्रम्य तदेव जगत्कारणम् आनन्दमयः इति उपदिशति जगत्कारणञ्च तदेक्षतबहु इति ईक्षणश्रवणात् सर्वज्ञ सर्वेश्वरः इत्युक्तम् तत्र वदति सिद्धान्ती जगत्कारणतया प्रतिपादितं ब्रह्म तद्ब्रह्मणः सुखप्रतिपत्तिः स्थूलारुन्धति न्यायेन तस्य ब्रह्मणः सुखप्रतिपत्तिः कथं भवति अन्नमयः प्राणमयः मनोमयः विज्ञानमयः इति रीत्या यदि प्रतिपत्तिर्भवति सा प्रतिपत्तिः सुखप्रतिपत्तिः सुखप्रतिपत्त्यर्थम् अन्नमयादीन् अनुक्रम्य तदेव जगत्कारणम् आनन्दमयः इति उपदिशति आनन्दमयः जगत्कारणमिति उपदिश्यते तर्हि पश्यन्तु सुख अन्नमयादीन् अनुक्रम्य तदेव जगत्कारणम् आनन्दमयः इति उपदिशति अर्थः जगत्कारणतया प्रतिपादितं ब्रह्म कुत्र ब्रह्मविदाप्नोति परम् आरभ्य सत्यं ज्ञानमनन्तं ब्रह्म इति ब्रह्म उक्तं तस्माद्वा इतस्मादात्मनः आकाशसम्भूतः इति ब्रह्मशब्दितस्य आत्मनः जगत्कारणत्वम् उक्तं तर्हि ब्रह्मणः जगत्कारणत्वम् उक्तं तस्य ब्रह्मणः ज्ञानं कथं भवति चेत् स्थूलारुन्धति न्यायेन सुखप्रतिपत्त्यर्थम् तत्र अन्नमयादिकम् उक्तम् अन्ते पर्यवसानम् आनन्दमये कृतं तर्हि सः आत्मा आनन्दमयः जगत्कारणं यत् ब्रह्म आत्मा स एव आत्मा आनन्दमयः इति लब्धम् जगत्कारणं च कः चेत् तदैक्षत ईक्षणश्रवणात् सर्वज्ञः सर्वेश्वरः एव इति पूर्वमेव उक्तमस्ति अतः पश्यतु आनन्दमयः एव जगत्कारणं च लब्धम् अस्तु जीवः एव आनन्दमयः इत्युच्यतां जगत्कारणम् इत्युच्यताम् इति चेत् तदैक्षतबहुस्यां प्रजाये इत्यनेन जगत्कारणत्वं सर्वशक्तौ सर्वेश्वरे सर्वज्ञेये भवति इति पूर्वमेव उपपादितम् तर्हि जगत्कारणम् आनन्दमयः आनन्दमयश्च तदैक्षत इत्यादि अनुसारेण सर्वज्ञः एव सर्वेश्वरः एव इति चेत् सत्यमुक्तं सति जीवान् नातिरिच्यते आनन्दमयः एव जगत्कारणं स्वीकरोमि सः जीवान् नातिरिच्यते अनेन जीवेन आत्मानं प्रविश्य तत्त्वमसि श्वेतकेतो इति कारणतया निर्दिष्टस्य जीवसामानाधिकरण्यनिर्देशात् भोः सः जीवान् नातिरिच्यते इति कथं वक्तुं शक्यते मयैव उक्तं किल तदैक्षत बहुस्यां प्रजायेय इति सर्वज्ञस्य सत्यसङ्कल्पस्यैव जगत्कारणत्वं प्रतिपादितं सद्विद्यायां स च जीवो न जगत्कारणम् आनन्दमयः सच्छब्दवाच्यः ईक्षणादियोगी परमात्मा इति निर्णीतं किल इति चेत् तत्र वदति ईक्षणादियोगी जीव एव कथं तत्रैव ऐदात्म्यं सर्वं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इति जीवपरयोः सामानाधिकरण्यनिर्देशात् जीवस्यैव जगत्कारणत्वम् उक्तमस्ति सामानाधिकरण्यं हि एकत्वप्रतिपादनपरम् एवञ्च जगत्कारणं ब्रह्मैव भवतु ब्रह्म आनन्दमयः भवतु आनन्दमयः जीव एव तत्त्वमसि इति तत्र उपसंहारः कृतः वर्तते यया युक्त्या भवता सर्वज्ञस्य सत्यसङ्कल्पस्यैव जगत्कारणत्वम् इत्युक्तं स एव युक्त्या मया उच्यते जीवस्यैव जगत्कारणत्वं तत्रैव किम् उक्तं जीवसामानाधिकरण्यम् उक्तम्
ईक्षापूर्विका च सृष्टि चेतनस्य जीवस्य उपपद्यते प्रधानस्य नोपपद्यते ईक्षापूर्विका सृष्टिः ईक्षणं चेतनधर्मः इत्युक्तम् ईक्षापूर्विका सृष्टि जीवस्य उपपद्यते चेतनत्वात् अतः ब्रह्मविदाप्नोति परमिति जीवस्य अचित्संसर्गवियुक्तं स्वरूपं प्राप्यतया उपदिश्यते तर्हि एवमर्थः ब्रह्मवित् आप्नोति परम् ब्रह्मवित् परं ब्रह्म आप्नोति ब्रह्मवित् यः जनः यः पुरुषः सः अचिद्वियुक्तं स्वस्वरूपं प्राप्नोति अचिद्वियुक्तस्वरूपस्य लक्षणमिदमुच्यते सत्यं ज्ञानमनन्तं ब्रह्म तैत्तिरीयप्रकरणं सर्वं स्मर्तव्यं तथैव तत्र अस्ति सत्यं ज्ञानमनन्तं ब्रह्म तद्रूपप्राप्तिरेव हि मोक्षः कथम् अशुद्धस्य जीवस्य शुद्धत्वप्राप्तिरेव मोक्षः तदेव उक्तमस्ति छान्दोग्ये न वै सशरीरस्य सतः प्रियाप्रिययोः अपहतिरस्ति अशरीरं भावसन्तं न प्रियाप्रिये स्पृशतः इति अतः जीवस्य अविद्यावियुक्तं स्वरूपं प्राप्यतया प्रक्रान्तम् आनन्दमयः इत्युपदिश्यते जीवस्य अविद्यावियुक्तं स्वरूपं प्राप्यतया प्रक्रान्तम् आनन्दमयः इति उपदिश्यते तथा हि शाखाचन्द्रन्यायेन आत्मस्वरूपं दर्शयितुम् अन्नमयः पुरुषः इति शरीरं प्रथमतः निर्दिश्य तदन्तरभूतं तस्य धारकं पञ्चवृत्तिप्राणम् सूक्ष्मतरत्वम् इति वक्तव्यं किल शरीरम् अन्नमयः पुरुषः इत्यनेन उक्तम् तदपेक्षया सूक्ष्मं किं तद्धारकं प्राण पञ्चवृत्तिप्राण तद्धारकः तदपेक्षया सूक्ष्मं किं तद्धारकः पञ्चवृत्तिप्राणः यावदस्मिन् शरीरे प्राणो वसति तावद् आयुः इति श्रुतिः यावद्धस्मिन् शरीरे प्राणो वसति तावद् आयुः इति श्रुतिः वर्तते एवञ्च तद्धारकः पञ्चवृत्तिप्राणः तस्यापि अन्तर्भूतं मनः यतः प्राणापेक्षयापि मनः सूक्ष्मं प्राणापेक्षयापि मनः सूक्ष्मं किल तदन्तरभूता च बुद्धिः तदन्तरभूता बुद्धिः विज्ञान प्राणमयः मनोमयः विज्ञानमयः तत्र बुद्ध्यवतरक्रमेण निर्दिश्य शाखाचन्द्रन्यायेन शाखाचन्द्रन्यायेन इत्युक्ते शाखायां चन्द्रः नास्ति प्रथमतः इयं शाखा तदुपरि सा शाखा तदुपरि सा शाखा तत्र चन्द्रः दृश्यते इति उच्यते किल शाखाचन्द्रन्यायेन इदम् उक्तमस्ति सर्वान्तरभूतं जीवात्मानम् अन्योन्तरात्मानन्दमयः इति उपदिश्य अन्तरात्मपरम्परां समापयति अंतरात्मपरंपराम आनंदमये समापयति आनंदमय जीव शुद्ध जीव अतः जीवात्मस्वरूपमेव ब्रह्मविदाप्नोति इति प्रक्रान्तं ब्रह्म तदेव आनंदमय इति उपदिष्टमिति निश्चीयते अत्र श्रुतप्रकाशिका अवश्यं कंठस्थीकर्तव्या शारीरत्वश्रवणात् एका युक्तिः शारीरत्वश्रवणम् एका युक्तिः जीव सामानाधिकरण्यम अपरा युक्ति विज्ञानमय शब्दस्य अंतःकरणपरत्वं विज्ञानमय शब्दः अंतःकरणपरः न जीवपरः सिद्धान्ते तु विज्ञानमय शब्दः जीवपरः विज्ञानमयो हि जीवः इति उच्यते विज्ञानमय शब्दस्य अंतःकरणपरत्वम् अपरा युक्तिः तदेव बुद्धिः इत्युक्तम् मूले बुद्धिर्नाम अंतःकरणम् प्राप्यत्वादेः परिशुद्धस्वरूपेऽपि उपपन्नत्वात् प्राप्यत्वं तावत् व्यतिरिक्ते किल भवति इति चेत् स्वस्यैव प्राप्यत्वं परिशुद्धत्वावस्थायां भवति एवञ्च शारीरत्वश्रवणं जीवसामानाधिकरण्यं विज्ञानमयशब्दस्य अन्तःकरणपरत्वं प्राप्यत्वस्य परिशुद्धस्वरूपे उपपन्नत्वं शरीरस्य उपलक्षणत्वेन तद्वियुक्तस्वरूपेण प्राप्यत्वादिसम्भवात् शरीरं तावत् उपलक्षणं शरीरं तु किञ्चित् कालं भवति तद्वियुक्तस्वरूपं तावत् प्राप्यं भवितुमर्हति इति अशरीरं वावसन्तम् इत्यत्र उक्तमस्ति मयट् प्रत्ययः स्वार्थिकः
मयट् प्रत्ययः आनन्दमयः तत्र मयट् प्रत्ययः स्वार्थिकः स्वार्थे मयट् एवञ्च विकारपरत्वं तु मयट् प्रत्ययस्य नास्ति जीवः आनन्दस्वरूपः भवति वर्तते किल विकारपरत्वं मयट् प्रत्ययस्य नास्ति परिशुद्ध एवं षड्भिः युक्तिभिः परिशुद्ध प्रत्यगात्मस्वरूपविषयम् इदं वाक्यमिति पूर्वपक्ष संग्रहः तत्र द्वौ साधकौ अन्ये तु शङ्कितदूषण अन्यथा सिद्धिरूपाः श्रवणं जीवसामानाधिकरण्य श्रवणञ्च साधकयुक्तिद्वयम् अन्ये तु शङ्कितदूषण अन्यथा सिद्धिरूपाः शङ्कितानि यानि दूषणानि तानि अन्यथा सिद्धानि इति विज्ञानमयशब्दः जीवपरः किल इत्येतत् अन्तःकरणपरः प्राप्यत्वं स्वस्मिन् कथं भवति प्राप्यत्वं स्वस्मिन् भवितुमर्हति इति एवं तु पूर्वपक्षसङ्ग्रहः अत्र उक्तः वर्तते।